ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाचे नमः। ॐ पद्मालयायै नमः। ॐ पद्मायै नमः। ॐ शुचये नमः। ॐ स्वाहायै नमः। ॐ स्वधायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्यै नमः। ॐ लक्ष्म्यै नमः। ॐ नित्यपुष्टायै नमः। ॐ विभावर्यै नमः। ॐ आदित्यै नमः। ॐ दित्यै नमः। ॐ दीप्तायै नमः। ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ क्रोधसम्भवायै नमः। ॐ अनुग्रहपदायै नमः। ॐ बुद्धये नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमृतायै नमः। ॐ दीप्तायै नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनिलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्माक्ष्यै नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवायै नमः। ॐ पद्ममुख्यै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालाधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रासादाभिमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ आह्लादजनन्यै नमः। ॐ पुष्ट्यै नमः। ॐ शिवायै नमः। ॐ शिव।